अथ 24 सर्गः। अथ प्रस्थाप्य सहरीन् सुग्रीवो दक्षिणाम् दिशम् अब्रवीन्मेघसङ्काशम् सुषेणम् नाम वानरम् तारायाः पितरम् राजा श्वशुरम् भीमविक्रमम् अब्रवीत् प्राञ्जलिर्वाक्यमभिगम्य प्रणम्य च महर्षिपुत्रम् मारीचमर्चिष्मन्तम् महाकपिम् वृतम् कपिवरैः शूरैर्महेन्द्रसदृशद्युतिम् बुद्धिविक्रमसम्पन्नम् वैनतेयसमद्युतिम् मरीचिपुत्रान् मारीचानर्चिर्माल्यान् महाबलान् ऋषिपुत्रांश्च तान् सर्वान् प्रतीचीमादिशद्दिशम् द्वाभ्याम् शतसहस्राभ्याम् कपीनाम् कपिसत्तमाः सुषेण प्रमुखा यूयम् वैदेहीम् परिमार्गथ सौराष्ट्रान् सह बाल्हीकांश्चन्द्रचित्रांस्तथैव च स्फीताञ्जनपदान् रम्यान् विपुलानि पुराणि च पुन्नागगहनम् कुक्षिम् बकुलोद्दालकाकुलम् तथा केतकखण्डांश्च मार्गध्वम् हरिपुङ्गवाः प्रत्यक्स्रोतोवहाश्चैव नद्यः शीतजलाः शिवाः तापसानामरण्यानि कान्तारगिरयश्च ये तत्र स्थलीर्मरुप्राया अत्युच्चशिशिराः शिलाः गिरिजालावृताम् दुर्गाम् मार्गित्वा पश्चिमान् दिशम् ततः पश्चिममागम्य समुद्रम् द्रष्टुमर्हथ तिमिलक्राकुलजलम् गत्वा द्रक्ष्यथ वानराः ततः केतकखण्डेषु तमालगहनेषु च कपयो विहरिष्यन्ति नारिकेलवनेषु च तत्र सीताम् च मार्गध्वम् निलयम् रावणस्य च वेलातलनिविष्टेषु पर्वतेषु वनेषु च मुरपैपत्तनम् चैव रम्यम् चैव जटापुरम् अवन्तीमङ्गलेपाम् च तथा चालक्षितम् वनम् राष्ट्राणि च विशालानि पत्तनानि ततस्ततः सिन्धुसागरयोश्चैव सङ्गमे तत्र पर्वतः महान् सोमगिरिर्नाम शतशृङ्गो महाद्रुमः तत्र प्रस्थेषु रम्येषु सिंहाः पक्षगमाः स्थिताः तिमिमत्स्यगजांश्चैव नीडान्यारोपयन्ति ते तानि नीडानि सिंहानाम् गिरिशृङ्गगताश्च ये दृप्तास्तृप्ताश्च मातङ्गास्तोयदस्वननिस्वनाः विचरन्ति विशालेऽस्मिन् स्तोयपूर्णे समम् ततः तस्य शृङ्गम् दिवस्पर्शम् काञ्चनम् चित्रपादपम् सर्वमाशु विचेतव्यम् कपिभिः कामरूपिभिः कोटिम् तत्र समुद्रस्य काञ्चनीम् शतयोजना दुर्दर्शाम् पारियात्रस्य गत्वा द्रक्ष्यथ वानराः कोट्यस्तत्र 24 गन्धर्वाणाम् तरस्विनाम् वसन्त्यग्निनिकाशानाम् घोराणाम् कामरूपिणाम् पावकार्चिः प्रतीकाशाः समवेताः समन्ततः नात्यासादयितव्यास्ते वानरैर्भीमविक्रमैः नादेयम् च फलम् तस्माद्देशात् किञ्चित् प्लवङ्गमैः दुरासदाहिते वीराः सत्त्ववन्तो महाबलाः फलमूलानि ते तत्र रक्षन्ते भीमविक्रमाः तत्र यत्नश्च कर्तव्यो मार्गितव्या च जानकी न हि तेभ्यो भयम् किञ्चित् कपित्वमनुवर्तत तत्र वैदूर्यवर्णाभो वज्रसंस्थानसंस्थितः नानाद्रुमलताकीर्णो वज्रो नाम महागिरिः श्रीमान् समुदितस्तत्र योजनानाम् 100 समम् गुहास्तत्र विचेतव्याः प्रयत्नेन प्लवङ्गमाः चतुर्भागे समुद्रस्य चक्रवान्नाम पर्वतः तत्र चक्रम् सहस्रारम् निर्मितम् विश्वकर्मणा तत्र 5 जनम् हत्वा हयग्रीवम् च दानवम् आजहार ततश्चक्रम् शङ्खम् च पुरुषोत्तमः तस्य सानुषु रम्येषु विशालासु गुहासु च रावणः सह वैदेह्या मार्गितव्यस्ततस्ततः योजनानि 64 नाम पर्वतः सुवर्णशृङ्गः सुमहानगाधे वरुणालये तत्र प्राग्ज्योतिषम् नाम जातरूपमयम् पुरम्
यस्मिन् वसति दुष्टात्मा नरको नाम दानवः तत्र सानुषु रम्येषु विशालासु गुहासु च रावणः सह वैदेह्या मार्गितव्यस्ततस्ततः तमतिक्रम्य शैलेन्द्रम् काञ्चनान्तरदर्शनम् पर्वतः सर्वसौवर्णो धारा प्रस्रवणायुतः तङ्गजाश्च वराहाश्च सिंहा व्याघ्राश्च सर्वतः अभिगर्जन्ति सततम् तेन शब्देन दर्पिताः यस्मिन् हरिहयः श्रीमान् महेन्द्रः पाकशासनः अभिषिक्तः सुरैराजा मेघो नाम स पर्वतः तमतिक्रम्य शैलेन्द्रम् महेन्द्रपरिपालितम् षष्टिम् गिरिसहस्राणि काञ्चनानि गमिष्यथ तरुणादित्यवर्णानि भ्राजमानानि सर्वतः जातरूपमयैर्वृक्षैः शोभितानि सुपुष्पितैः तेषाम् मध्ये स्थितो राजा मेरुरुत्तमपर्वतः आदित्येन प्रसन्नेन शैलो दत्तवरः पुरा तेनैव मुक्तः शैलेन्द्रः सर्व एव त्वदाश्रयाः मत्प्रसादाद्भविष्यन्ति दिवा रात्रौ च काञ्चनाः त्वयि ये चापि वत्स्यन्ति देवगन्धर्वदानवाः ते भविष्यन्ति भक्ताश्च प्रभया काञ्चनप्रभाः विश्वे देवाश्च वसवो मरुतश्च दिवौकसः आगत्य पश्चिमाम् सन्ध्याम् मेरुमुत्तमपर्वतम् आदित्यमुपतिष्ठन्ति तैश्च सूर्योऽभिपूजितः अदृश्यः सर्वभूतानामस्तम् गच्छति पर्वतम् योजनानाम् सहस्राणि दशतानि दिवाकरः मुहूर्तार्धेन तम् शीघ्रमभियाति शिलोच्चयम् शृङ्गे तस्य महद्दिव्यम् भवनम् सूर्यसन्निभम् प्रासादगणसम्बाधम् विहितम् विश्वकर्मणा शोभितम् तरुभिश्चित्रैर्नानापक्षिसमाकुलैः निकेतम् पाशहस्तस्य वरुणस्य महात्मनः अन्तरामेरुमस्तम् च तालो दशशिरा महान् जातरूपमयः श्रीमान् भ्राजते चित्रवेदिकः तेषु सर्वेषु दुर्गेषु सरस्सु च सरित्सु च रावणः सह वैदेह्या मार्गितव्यस्ततस्ततः यत्र तिष्ठति धर्मज्ञस्तपसा स्वेन भावितः मेरुसावर्णिरित्येष ख्यातो वै ब्रह्मणा समः प्रष्टव्यो मेरुसावर्णिर्महर्षिः सूर्यसन्निभः प्रणम्य शिरसा भूमौ प्रवृत्तिम् मैथिलीम् प्रति एतावज्जीवलोकस्य भास्करो रजनीक्षये कृत्वा वितिमिरम् सर्वमस्तम् गच्छति पर्वतम् एतावद्वानरैः शक्यम् गन्तुम् वानरपुङ्गवाः अभास्करममर्यादम् न जानीमस्ततः परम् अवगम्य तु वैदेहीम् निलयम् रावणस्य च अस्तम् पर्वतमासाद्य पूर्णे मासे निवर्तत ऊर्ध्वम् मासान्नवस्तव्यम् वसन्वध्यो भवेन्मम सहैव शूरो युष्माभिः श्वशुरो मे गमिष्यति श्रोतव्यम् सर्वमेतस्य भवद्भिर्दिष्टकारिभिः गुरुरेष महाबाहुः श्वशुरो मे महाबलः भवन्तश्चापि विक्रान्ताः प्रमाणम् सर्व एव हि प्रमाणमेनम् संस्थाप्य पश्यध्वम् पश्चिमान् दिशम् दृष्टायाम् तु नरेन्द्रस्य पत्न्याममिततेजसः कृतकृत्या भविष्यामः कृतस्य प्रतिकर्मणा अतोऽन्यदपि यत्कार्यम् कार्यस्यास्य प्रियम् भवेत् सम्प्रधार्य भवद्भिश्च देशकालार्थसंहितम् ततः सुषेण प्रमुखाः प्रवङ्गाः सुग्रीववाक्यम् निपुणम् निशम्य आमन्त्र्य सर्वे प्लवगाधिपम् ते जग्मुर्दिशन्ताम् वरुणाभिगुप्ताम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 42 सर्गः।